గోవింద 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 प्राञ्चमुपा उपदधाति दधाति दाधार दाधार यजमानलोकम् यजमानलोकन्न यजमानलोकमिति यजमानलोकम् न पशूनाम् पशूनाञ्च च यजमानस्य यजमानस्य च प्राणम् प्राणमपि प्राणमिति प्राणम् अपि दधाति दधात्यथो अथो खलु अथो इत्यथो खल्विष्टकायाः इष्टकाया आदृण्णम् आदृण्णमनु आदृण्णमित्यादृण्णम् अनूप उपदधाति दधाति प्राणानामुत्सृष्ट्यै प्राणानामिति प्राणानाम् उत्सृष्ट्यै द्रप्सः उत्सृष्ट्या इत्युत्सृष्ट्यै द्रप्सश्च स्कन्द च स्कन्देति अभिमृशति मृशति होत्रासु होत्रास्वेव एवैनम् प्रति प्रतिष्ठापयति स्थापयति सृजौ उपदधाति दधात्याज्यस्य आज्यस्य पूर्णाम् दध्नः कार्ष्मर्यमयीमिति कार्ष्मर्यमयीम् दध्नः पूर्णामौदुम्बरीम् इयम् वै कार्ष्मर्यमयी कार्ष्मर्यमय्यसौ कार्ष्मर्यमयीति कार्ष्मर्यमयी असावौदुम्बरी औदुम्बरी इमे एव इमे इतीमे उपधत्ते धत्ते उपदधाति दधाति न हि मे इमे विदुषा इमे इतीमे यदुषाप्तुम् आप्तुमर्हति अर्हति दक्षिणाम् कार्ष्मर्यमयीमुत्तराम् कार्ष्मर्यमयीमिति कार्ष्मर्यमयीम् उत्तरामौदुम्बरीम् उत्तरामित्युत्तराम् औदुम्बरीम् तस्मादस्याः असौ उत्तराज्यस्य उत्तरेत्युत्तरा आज्यस्य पूर्णाम् कार्ष्मर्यमयीम् वज्रः कार्ष्मर्यमयीमिति कार्ष्मर्यमयीम् वज्रो वै आज्यम् वज्रः कार्ष्मर्यः कार्ष्मर्यो वज्रेणैव एव यज्ञस्य दक्षिणतो रक्षागुंसि
रक्षागस्य अपहन्ति हन्ति रध्नः रध्नः पूर्णामौदुम्बरीम् औदुम्बरीम् पशवः पशवो वै दध्योर्गुदुम्बरः उदुम्बरः पशुष्वेव एवोर्जम् दधाति पूर्णे इति पूर्णे उपदधाति पूर्णे एव पूर्णे इति पूर्णे एनममुष्मिन्लोके लोक उपतिष्ठेते विराजी तिष्ठेते इति तिष्ठेते विराज्यग्निः विराजीति विराजी अग्निश्चेतव्यः चेतव्य इति इत्याहुः आहुस्राजवै विराडिति विराट् यत्सृजौ उपदधाति विराजी उपदधातीत्युपदधाति विराज्येव विराजीति विराजी एवाग्निम् चिनुते यज्ञमुखे वै यज्ञमुखे इति यज्ञमुखे वै क्रियमाणे यज्ञम् यज्ञगुं रक्षागुंसि जिघागुं सन्ति यज्ञमुखगुं रुक्मः यज्ञमुखमिति यज्ञमुखम् रुक्मो यद्रुक्मम् व्याघारयति यज्ञमुखात् व्याघारयतीति आघारयति यज्ञमुखादेव यज्ञमुखादिति यज्ञमुखात् एव रक्षागुंसि रक्षागस्य अपहन्ति हन्ति पञ्चभिर्व्याघारयति पञ्चभिरिति पञ्चाभिः व्याघारयति पाङ्गः व्याघारयतीति आघारयति पाङ्गो यज्ञः यज्ञो यावानेव एव यज्ञः तस्मात् रक्षागुंसि रक्षागस्य अपहन्ति अक्ष्णया व्याघारयति तस्मात् व्याघारयतीति आघारयति तस्मादक्ष्णया पशवोऽङ्गानि प्रहरन्ति प्रतिष्ठित्या इति प्रतिष्ठित्यै स्वयमातृण्णामिति स्वयम् आतृण्णाम् उपदधाति इयम् वै स्वयमातृण्णे माम् स्वयमातृण्णेति स्वयम् आतृण्णा इमामेव उपधत्ते उपघ्रापयति प्राणमेव प्राणमिति प्राणम् अस्याम् दधात्यथो प्राजापत्यः अथोरित्यथो प्राजापत्यो वै प्राजापत्यगिति प्राजापत्यः
वा अश्वः अश्वः प्रजापतिना प्रजापतिनैव प्रजापतिनेति प्रजापतिना एवाग्निम् अग्निम् चिनुते चिनुते प्रथमा प्रथमेष्टका इष्टकोपधीयमाना उपधीयमाना पशूनाम् उपधीयमानेत्युपधीयमाना पशूनाम् च यजमानस्य यजमानस्य च प्राणम् प्राणमपि प्राणमिति प्राणम् अपि दधाति दधाति स्वरमादृण्णा स्वरमादृण्णा भवति स्वरमादृण्णेति स्वरम् आदृण्णा भवति प्राणानाम् प्राणानामुत्सृष्ट्यै प्राणानामिति प्राणानाम् उत्सृष्ट्या अथो उत्सृष्ट्या इत्युत्सृष्ट्यै अथो सुवर्गस्य अथो इत्यथो स्वर्गस्य लोकस्य स्वर्गस्येति सुवहागस्य लोकस्यानुख्यात्यै अनुख्यात्या अग्नौ अनुख्यात्या इत्यनुख्यात्यै अग्नावग्निः अग्निश्चेतव्यः चेतव्य इति इत्याहुः आहुरेषः एष वै वा अग्निः अग्निर्वैश्वानरः वैश्वानरो यद्ब्राह्मणः ब्राह्मणस्तस्मै तस्मै प्रथमाष्टकाम् इष्टकाम् यजुष्कृताम् यजुष्कृताम् यजुष्कृतामिति यजुः कृताम् प्रयच्छेत् यच्छेत्ताम् ताम् ब्राह्मणः ब्राह्मणश्च चोप उपदध्याताम् दध्यातामग्नौ अग्नावेव एव तदग्निम् अग्निम् चिनुते चिनुत ईश्वरः ईश्वरो वै वा एषः एष आर्तिम् आर्तिमार्तोः आर्तोर्यः आर्तोरित्या अर्तोः यो विद्वान् अविद्वानिष्टकाम् इष्टकामुपदधाति उपदधाति त्रीन् उपदधातीत्युपदधाति त्रीन् वरान् वरान् दद्यात् दद्यात्त्रयः त्रयो वै वै प्राणाः प्राणाः प्राणानाम् प्राणा इति प्राणाः प्राणानागस्मृत्यै प्राणानामिति प्राणानाम् स्मृत्यै द्वौ द्वावेव एव देयौ देयौ द्वौ द्वौ हि प्राणौ प्राणावेकः प्राणाविति प्राणौ एक एव देयः देय एकः एको हि प्राणः प्राणः पशुः प्राण इति प्राणः पशुर्वै वा एषः एष यदग्निः अग्निर्न न खलु खलु वै वै पशवः पशव आयवसे आयवसे रमन्ते रमन्ते दूर्वेष्टकाम् दूर्वेष्टकामुप दूर्वेष्टकामिति दूर्वा इष्टकाम् उपदधाति दधाति पशूनाम् पशूनाम् धृत्यै धृत्यै द्वाभ्याम् द्वाभ्याम् प्रतिष्ठित्यै प्रतिष्ठित्यै काण्डात् काण्डात्
प्रतिष्ठित्या इति प्रतिष्ठित्यै काण्डात् काण्डात् प्ररोहन्ति काण्डात् काण्डादिति काण्डात् काण्डात् प्ररोहन्तीति प्ररोहन्तीति प्ररोहन्ति इत्याह आह काण्डेन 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 हि काण्डेन काण्डेनेति काण्डेन काण्डेन ह्येषा एषा प्रतिष्ठति प्रतिष्ठत्येव प्रतिष्ठतीति प्रतिष्ठति एव नः नो दूर्वे दूर्वे प्रतनु तनु सहस्रेण सहस्रेण शतेन शतेन चेति इत्याह आह साहस्रः साहस्रः प्रजापतिः प्रजापतिः प्रजापतेः प्रजापतिरिति प्रजापतिः प्रजापतेराप्त्यै प्रजापतेरिति प्रजापतेः आप्त्यै देवलक्ष्मम् देवलक्ष्मम् वै देवलक्ष्ममिति देवलक्ष्मम् वै त्र्यालिखिता त्र्यालिखिता ताम् त्र्यालिखितेति त्रिआलिखिता तामुत्तरलक्ष्माणम् उत्तरलक्ष्माणम् देवाः उत्तरलक्ष्माणमित्युत्तरलक्ष्माणम् देवा उपादधत अदधताधरलक्ष्माणम् अधरलक्ष्माणमसुराः अधरलक्ष्माणमित्यधरलक्ष्माणम् असुरायम् यम् कामयेत कामयेत वसीयान् स्यात् स्यादिति इत्युत्तरलक्ष्माणम् उत्तरलक्ष्माणम् तस्य उत्तरलक्ष्माणमित्युत्तरलक्ष्माणम् तस्योप उपदध्यात् दध्याद्वसीयान् वसीयानेव एव भवति भवति यम् कामयेत कामयेत पापीयान् स्यात् स्यादिति इत्यधरलक्ष्माणम् अधरलक्ष्माणम् तस्य अधरलक्ष्माणमित्यधरलक्ष्माणम् तस्योप उपदध्यात् दध्यादसुरयोनिम् असुरयोनिमेव असुरयोनिमित्यसुरयोनिम् एवैनम् एनमनु अनुपरा परा भावयति भावयति पापीयान् भवति भवति त्र्यालिखिता त्र्यालिखिता भवति त्र्यालिखितेति त्रिआलिखिता भवति इमे वै लोकाः लोकास्त्र्यालिखिता त्र्यालिखितैभ्यः त्र्यालिखितेति त्रिआलिखिता एभ्य एव लोकेभ्यः लोकेभ्यो भ्रातृजमन्तः अन्तरेति एत्यङ्गिरसः अङ्गिरसः सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् यतः पुरोडाशः पुरोडाशः कूर्मः कूर्मो भूत्वा नो प्रासर्पत् असर्पद्यत् यत्कूर्ममुपदधाति यथा उपदधातीत्युपदधाति यथा क्षेत्रविदञ्जसा क्षेत्रविदिति क्षेत्रविद अञ्जसा नयति नयत्येवम् एवमेव एवैनम् एनम् कूर्मः सुवर्गम् लोकम् सुवर्गमिति सुवः
लोकमञ्जसा अञ्जसा नयति मेधः मेधो वै वा एषः एष पशूनां यत्कूर्मः कूर्मो कूर्ममुपदधाति स्वम् उपदधातीत्युपदधाति स्वमेव एव मेधम् पश्यन्तः पशवः उपतिष्ठन्ते श्मशानम् वै वा एतत् क्रियते यत् यन्मृतानाम् पशूनागम् शीरुषाण्युपधीयन्ते यत् उपधीयन्त इत्युपधीयन्ते यज्जीवन्तम् कूर्ममुपदधाति तेन उपदधातीत्युपदधाति तेनाश्मशानचिद्वास्तव्यः अश्मशानचिदित्यश्मशानाचित् वास्तव्यो वै वा एषः एष यत्कूर्मः कूर्मो मधुवादाः वादाऋतायते ऋतायत इत्युतायते इति दध्ना मधुमिश्रेणेति मधुमिश्रेण अभ्यनक्ति स्वदलत्येव एवैनम् ग्राम्यम् वै वा एतदन्नम् दध्यारण्यम् मधु यद्दध्ना मधुमिश्रेणाभ्यनक्ति मधुमिश्रेणेति मधुमिश्रेण अभ्यनक्तीत्यभिअनक्ति उभयस्यावरुध्यै मही अवरुद्ध्या इत्यवरुध्यै महीद्योः पृथिवी च नः न इति इत्याह आभ्यामेव एनमुभगतः परिगृह्णाति प्राञ्चमुपदधाति सुवर्गस्य लोकस्येति सुमहागस्य लोकस्य समष्ट्यै पुरस्तात् समष्ट्या इति समष्ट्यै पुरस्तात् प्रत्यञ्चमुपदधाति तस्मात् पुरस्तात् प्रत्यञ्चः पशवो मेधमुपतिष्ठन्ते यः यो वै वा अपनाभिमित्यपनाभिम् अग्निम् चिनुते यजमानस्य नाभिमनो प्रविशति सः स एनमीश्वरः ईश्वरो हिगुंसितोरुलोखलमुपदधाति एषा वै वा अग्नेर्नाभिः
नाभिः सनाभिमेव सनाभिमिति सा नाभिम् एवाग्निम् अग्निम् चिनुते हिगुंसायै अहिगुंसाया औदुम्बरम् भवति ऊर्ध्वै वा उदुम्बरः उदुम्बर ऊर्जमेव एवावा अवरुन्धे मध्यतः उपदधाति मध्यतः मध्यत एवास्मै अस्मा ऊर्जम् दधाति तस्मान्मध्यतः मध्यत ऊर्जा भुञ्जत इयद्भवति प्रजापतिना यज्ञमुखेन प्रजापतिनेति प्रजापतिना यज्ञमुखेन संमिदम् यज्ञमुखेनेति यज्ञमुखेन संमिदमिति संमिदम् अवहन्ति हन्त्यन्नम् अन्नमेव एवाकः वैष्णव्यर्चा ऋचोप उपदधाति विष्णुः विष्णुर्वै यज्ञः यज्ञो वैष्णवा वनस्पतयो यज्ञ एव यज्ञम् प्रति स्थापयति विस्थापयति येषाम् वै वा एतल्लोकानाम् ज्योतिः संभृतं यत् संभृतमिति संभृतम् उखामुपदधाति उपदधात्येभ्यः उपदधातीत्युपदधाति एभ्य एव लोकेभ्यः ज्योतिरव अवरुन्धे मध्यतः मध्यत उपदधाति मध्यतः मध्यत अस्मै ज्योतिर्दधाति तस्मान्मध्यतः मध्यतो आस्महे सिगताभिः पूरयत्येतद्वै वा अग्नेर्वैश्वानरस्य रूपकम् रूपेणैव एव वैश्वानरमव अवरुन्धेयम् यम् कामलेत क्षोधुकः स्यादिति ऊनाम् तस्योप उपदध्यात् क्षोधुक एव भवति यम् कामलेतानुपदस्यदन्नम् अनुपदस्यदित्यनुपदस्यत् अन्नमद्यादिति पूर्णाम् तस्योप उपदध्यादनुपदस्यत् अनुपदस्यदेव अनुपदस्यदित्यनुपदस्यत् एवान्नम् अन्नमत्ति सहस्रम्
सहस्रं वै प्रति पुरुषः पशूनां यच्छति सहस्रमन्ये पशवः मध्ये पुरुषशीर्षमिति पुरुषशीर्षम् उपदधाति सवीर्यत्वायेति सवीर्यात्वाय उखायामपि दधाति प्रतिष्ठामिति प्रतिष्ठाम् एनद्गमयति व्यर्थम् वै व्यर्थमिति विरुद्धम् वा एतत् प्राणैरमेध्यम् प्राणैरिति प्राणैः अमेध्यं यत्पुरुषशीर्षममृतम् पुरुषशीर्षमिति पुरुषशीर्षम् अमृतम् खलु वै प्राणा अमृतम् प्राणा इति प्राणाः अमृतकम् हिरण्यम् प्राणेषु हिरण्यशल्कान् प्राणेष्विति प्राणेषु हिरण्यशल्कान् प्रति हिरण्यशल्कानिति हिरण्यशल्कान् प्रत्यस्यति अस्यति प्रतिष्ठामिति प्रतिष्ठाम् एनद्गमयित्वा प्राणैः सम् प्राणैरिति प्राणैः समर्थयति अर्धयति दध्ना मधुमिश्रेण पूरयति मधुमिश्रेणेति मधुमिश्रेण पूरयति मधव्योऽसानीति इति श्रुतादङ्केन मेध्यत्वाय श्रुतादङ्केनेति श्रुता आतङ्केन मेध्यत्वाय ग्राम्यम् मेध्यत्वायेति मेध्यात्वाय ग्राम्यम् वै वा एतदन्नम् दध्यारण्यम् आरण्यम् मधु यद्दध्ना मधुमिश्रेण पूरयति मधुमिश्रेणेति मधुमिश्रेण पूरयत्युभयस्यावरुध्ये पशुशीर्षाणि अवरुद्ध्या इत्यवरुध्ये पशुशीर्षाणीति पशुशीर्षाणि उपदधाति पशवो वै पशुशीर्षाणि पशून् पशुशीर्षाणीति पशुशीर्षाणि पशूनेव रुन्धेयम् यम् कामलेता पशुः अपशुः स्यादिति विशोचीनानि तस्योप उपदध्याद्विशोचः विशोच अस्मात् पशून् दधात्यपशुः अपशुरेव भवति यम् कामलेत पशुमान् स्यात् पशुमानिति पशुमान् स्यादिति इति समीचीनानि तस्योप उपदध्यात्
दध्यात् समीचः समीच एवास्मै अस्मै पशून् पशून् दधाति दधाति पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवति पुरस्तात् पुरस्तात् प्रतीचीनम् प्रतीचीनमश्वस्य अश्वस्योप उपदधाति दधाति पश्चात् पश्चात् प्राचीनम् प्राचीनमृषभस्य ऋषभस्यापशवः अपशवो वै वा अन्ये अन्ये गो अश्वेभ्यः पशवः गो अश्वेभ्य इति गो अश्वेभ्यः पशवो गो अश्वानेव गो अश्वानिति गो अश्वान् एवास्मै अस्मै समीचः समीचो दधाति दधात्येतावन्तः एतावन्तो वै पशवः पशवो द्विपादः द्विपादश्च द्विपाद इति द्विपादः चतुष्पादः चतुष्पादश्च चतुष्पाद इति चतुःपादः तान् वै वा एतदग्नौ प्रदधाति दधाति यत् पशुशीर्षाण्युपदधाति पशुशीर्षाणीति पशुशीर्षाणि उपदधात्यमुम् उपदधातीत्युपदधाति अमुमारण्यम् आरण्यमनु अनुते ते दिशामीति इत्याह आह ग्राम्येभ्यः एव पशुभ्यः आरण्यान् पशुभ्य इति पशुभ्यः आरण्यान् पशून् शुचमनु अनोत् उत्सृजति सृजति तस्मात् समावत् पशूनाम् प्रजायमानानामारण्याः प्रजायमानानामिति प्रजायमानानाम् आरण्याः पशवः कनीरागुंसः शुचा हि हृदाः सर्पशीर्षमिति सर्पशीर्षम् उपदधाति दधाति यैव एव सर्पे तामेव अवरुन्धे यत्समीचीनम् पशुशीर्षैरुपदध्यात् पशुशीर्षैरिति पशुशीर्षैः उपदध्यात् ग्राम्यान् उपदध्यादित्युपदध्यात् ग्राम्यान् पशून् दगुंशुकाः स्युर्यत् यद्विशोचीनमारण्यान् यजुरेव वदेदव तान् रुन्धे या सर्पेण न ग्राम्यान् पशून् हिनस्ति नारण्यार्थो अथो इत्यथो खलु उपधेयमेव
उपधेयमित्युपाध्येयम् एव यत् यदुपदधाति उपदधाति च उपदधातीत्युपदधाति तेन ताम् त्विषिमव अवरुन्धे रुन्धेया या सर्पे सर्पे यत् यद्यजुः यजुर्वदति वदति तेन तेन शान्तम् शान्तमिति शान्तम् पशुर्वै वा एषः एष यत् यदग्निः अग्निर्योनिः योनिः खलु खलु वै वा एषा एषा पशोः पशोर्वि विक्रियते क्रियते यत् यत्प्राचीनम् प्राचीनमैष्टकात् ऐष्टकात् यजुः यजुः क्रियते क्रियते रेतः रेतोपस्याः अपस्या अपस्याः अपस्या उपदधाति दधाति योनौ योनावेव एव रेतः रेतो दधाति दधाति पञ्च पञ्चोप उपदधाति दधाति पान्ताः पान्ताः पशवः पशवः पशून् पशूनेव एवास्मै अस्मै प्रजनयति जनयति पञ्च पञ्च दक्षिणतः दक्षिणतो वज्रः वज्रो वै वा अपस्याः अपस्या वज्रेण वज्रेणैव एव यज्ञस्य दक्षिणतः दक्षिणतो रक्षागुंसि रक्षागस्य अपहन्ति हन्ति पञ्च पञ्च पश्चात् पश्चात् प्राचीः प्राचीरुप उपदधाति दधाति पश्चात् पश्चाद्वै वै प्राचीनम् प्राचीनगम् रेतः रेतो धीयते धीयते पश्चात् पश्चादेव एवास्मै अस्मै प्राचीनम् प्राचीनगम् रेतः रेतो दधाति दधाति पञ्च पञ्च पुरस्तात् पुरस्तात् प्रतीचीः प्रतीचीरुप उपदधाति दधाति पञ्च पञ्च पश्चात् पश्चात् प्राचीः प्राचीस्तस्मात् तस्मात् प्राचीनम् प्राचीनगम् रेतः रेतो धीयते धीयते प्रतीचीः प्रतीचीः प्रजाः प्रजा जायन्ते प्रजा इति प्रजाः जायन्ते पञ्च पञ्चोत्तरतः उत्तरतश्छन्दस्याः उत्तरत इत्युत्तरतः छन्दस्याः पशवः पशवो वै वै छन्दस्याः छन्दस्याः पशून् पशूनेव एव प्रजातान् प्रजातान् स्वम् प्रजातानिति प्रजातान् स्वमानदनम् आनदनमित्यानदनम् अभिपरि पर्यूहते ऊहत इयम् वै अग्नेः अग्नेरतिदाहात् अतिदाहादभिभेत् अतिदाहादित्यतिदाहात् अभिभेत् सा सैताः एता अपस्याः श्रियः कान्तार कल्याण निधने निधनेर्थिरा श्रीवेङ्कटेश्वरार्पणमस्तु।
वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ नारायणाय